श्रीभुवनेश्वरि पञ्जरस्तोत्रम् इदं श्रीभुवनेश्वर्याः पञ्जरम् भुवि दुर्लभम् येन संरक्षितो मर्त्यो बाणे शस्त्रैर्न भाव्यते व्याघ्र कृत्या चौराद्युपद्रवै नद्यम्भुधरणि विद्युत्कृशानुभुजगारिभिः सौभाग्यारोग्यसम्पत्ति कीर्तिकांति यशोर्थदम् ॐ क्रों श्रीं ह्रीं ऐं सौं पूर्वेधिष्ठाया मां पाहि चक्रिणी भुवनेश्वरी योगविद्ये महामाये गणसेविते कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करी देवी देवी महादेवी मम शत्रून् विनाशय उत्तिष्ठपुरुषे किम् स्वपिषि भयम् मे समुपस्थितम् यदि शक्यमशक्यं तन्मे भगवति शमयस्वाहा त्रैलोक्यमोहिन्ये विद्महे विश्वजनन्यै धीमहि तन्नः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं ममाग्नेयां स्थिता पाहि गदिनी भुवनेश्वरी योगविद्ये महामाये योगिनी गणसेविते कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करी देवी देवी महादेवी मम शत्रून् विनाशया उत्तिष्ठपुरुषे क्विं स्वपि शिभयम् मे यदि तन्मे भगवति शमयस्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहे तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं मां सौम् याम्ये धिष्ठाय पाहि शङ्किनी भुवनेश्वरे योगविद्ये महामाये योगिनी गणसेविते कृष्णवर्णे महद्भूते बृहत्कर्णे भयंकरी, देवदेवी महादेवी मम शत्रून्विनाशय उत्तिष्ठपुरुषे क्विन् स्वपिषि भयम् मे समुपस्थितम् यदि शक्यमशक्यं तन्मे भगवती शमय त्रैलोक्यमोहिन्ये विद्महे विश्वजनन्यै धीमहि तन्नः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं नैऋत्यै मांसिता पाहि खड्गिनी भुवनेश्वरी योगविद्ये महामाये योगिनी गणसेविते कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करी देवी देवी महादेवी मम शत्रून्विनाशया उत्तिष्ठपुरुषे पुरुषेकिं स्वपिषि भयम् मे समुपस्थितम् यदि शक्यमशक्यम् तन्मे भगवति शमय त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐन् स्वाम् पश्चिमे मां स्थिता पाहि पाशिनी भुवनेश्वरी योगविद्ये महामाये गणसेविते, कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करी देवी देवि महादेवी मम शत्रून् विनाशय उत्तिष्ठपुरुषे किं स्वपिषि भयं मे समुपस्थितम् यदि शक्यमशक्यं तन्मे भगवति शमय त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं वायुव्ये मां स्थिता भुवनेश्वरी योगविद्ये महामाये योगिणि गणसेविते कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करे देवी देवी महादेवी मम शत्रून् विनाशय उत्तिष्ठपुरुषे किं स्वपि शिवयम् मे समुपस्थितम् यदि शक्यमशक्यम् तन्मे भगवति शमयस्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं मां पाहि चापिनी भुवनेश्वरी योगविद्ये महामाये योगिनी गणसेविते कृष्णवर्णे महद्भूते बृहत्कर्णे भयङ्करी देवी देवी महादेवी मम शत्रून् विनाशय उत्तिष्ठपुरुषे किम् स्वपिषी भयं मे समुपस्थितम् यदि शक्यमशक्यं तन्मे भगवति शमयस्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं ईशेधिष्ठाय मां पाहि शूलिनी भुवनेश्वरी योगविद्ये महामाये गणसेविते कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करे देवि देवी, देवी महादेवी मम विनाशय। उत्तिष्ठपुरुषे क्विम् स्वपि शी भयम् मे समुपस्थितम् यदि शक्यमशक्यं तन्मे भगवति शमय स्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहे तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं ऊर्ध्वेऽधिष्ठाय मां पाहि पद्मिनी भुवनेश्वरी योगविद्ये महामाये गणसेविते कृष्णवर्णे महद्भूते बृहत्कर्णे भयङ्करे देवी देवी महादेवी मम शत्रून्विनाशय उत्तिष्ठपुरुषे क्विं स्वपि शिभयं मे समुपस्थितम् यदि शक्यमशक्यम् तन्मे भगवती शमय स्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं श्रीं मां सौ अधस्तन्माम् स्थिता पाही वाणिनी भुवनेश्वरी योगविद्ये महामाये गणसेविते, कृष्णवर्णे महाद्भूते बृहत्कर्णे भयंकरी, देवी देवी महादेवी मम शत्रून्विनाशय उत्तिष्ठपुरुषे किं स्वपि शीभयं मे समुपस्थितम् यदि शक्यमशक्यम् तन्मे भगवति शमय स्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं अग्रतो मां सदा पाहि साङ्कुशे भुवनेश्वरी योगविद्ये महामाये गणसेविते। कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करी देवी देवी महादेवी मम शत्रून् विनाशय पुरुषे क्विं स्वपिषि भयं मे समुपस्थितं यदि शक्यमशक्यं तन्मे भगवति शमयस्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् ॐ क्रों श्रीं ह्रीं ऐं सौं पृष्टतो मां स्थिता पाहि वरदे भुवनेश्वरे योगविद्ये महामाये गणसेविते कृष्णवर्णे महाद्भूते बृहत्कर्णे भयङ्करी देवी देवी महादेवी मम शत्रून् विनाशया उत्तिष्ठपुरुषे क्विम् स्वपि शिभयम् मे समुपस्थितम् यदि शक्यमशक्यं तन्मे भगवति शमय त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् सर्वतो मां सदा पाहि सायुधे भुवनेश्वरी योगविद्ये महामाये योगिनी गणसेविते कृष्णवर्णे महद्भूते बृहत्कर्णे भयङ्करी देवी देवी महादेवी मम शत्रून्विनाशया उत्तिष्ठपुरुषे क्विं स्वपिषि भयं मे समुपस्थितम् यदि शक्यमशक्यं तन्मे भगवति शमय स्वाहा त्रैलोक्यमोहिन्यै विद्महे विश्वजनन्यै धीमहि तन्नः शक्तिः प्रचोदयात् फलश्रुति प्रोक्तादिन्मनवो देवी चतुर्दशशुभप्रदा एतत्पञ्जरमाख्यातम् सर्वरक्षाकरम् नृणाम् गोपनीयम् प्रयत्नेन स्वयोनिरिव पार्वती न भक्ताय प्रदातव्यम् नाशिष्याय कदाचन सिद्धिकामो महादेवी गोपयोन्मातृजारवत् भयकाले होमकाले पूजाकाले विशेषतः दीपस्यारम्भकाले वै यः कुर्यात् पञ्जरम् सुधीः सर्वान् कामान्मवाप्नोति प्रत्योर्हैर्नाभिभूयते रणे राजकुले द्यूते सर्वत्र विजयीभवेत् कृत्या रोगपिशाचाद्यैर्न कदाचित् प्रबाध्यते प्रातःकाले च मध्याह्ने सन्ध्यामायार्धरात्रके यः कुर्यात् पञ्जरं मर्त्यो देवीं ध्यात्वा समाहितः कालमृत्युमपि प्राप्तम् जयेधत्र न संशयः ब्रह्मास्त्रादिनीशस्त्राणि तद्गात्रम् न लगन्ति च पुत्रवान् धनावान् लोके यशस्वी जायते नरः इति श्रीभुवनेश्वरी पञ्जरस्तोत्रम् सम्पूर्णम्